प्यारे भक्तों, हनुमान जी महाराज की कृपा अगर किसी भक्त पे हो जाए तो उसकी शत्रु बाधा तुरंत ही दूर हो जाती है। हनुमान जी महाराज अपने भक्तों पर तुरंत ही कृपा करने वाले हैं। मंगलवार के दिन बजरंग बली के अगर हम इन मंत्रों का जाप करते हैं तो अति उत्तम माना जाता है। मंगलवार के दिन हनुमान जी के कुछ शक्तिशाली मंत्र जो हम आपको बताने वाले हैं, अगर आप वो जाप कर लेते हैं तो आपके घर में आई हुई कोई भी बाधा, शत्रु बाधा, रोग, मुकदमा, परेशानी सब दूर खत्म हो जाते हैं। आर्थिक संकट सब खत्म हो जाते हैं। हनुमान जी महाराज अपने भक्तों पर तुरंत ही कृपा करते हैं और मंगलवार के दिन हनुमान जी की महाराज के शक्तिशाली मंत्रों का जाप करना बहुत ही फलदायी होता है। मनोजवं मारुततुल्य वेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसां नमामि। श्रीरामदूतं शिरसां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसां नमामि। श्रीरामदूतं शिरसां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसां नमामि। श्रीरामदूतं शिरसां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसां नमामि। श्रीरामदूतं शिरसां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसां नमामि। श्रीरामदूतं शिरसां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसां नमामि। श्रीरामदूतं शिरसां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसां नमामि। श्रीरामदूतं शिरसां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसां नमामि। श्रीरामदूतं शिरसां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसां नमामि। श्रीरामदूतं शिरसां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसां नमामि। श्रीरामदूतं शिरसां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसां नमामि।
श्रीरामदूतं शिरसां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसां नमामि। श्रीरामदूतं शिरसां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसां नमामि। श्रीरामदूतं शिरसां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसां नमामि। श्रीरामदूतं शिरसां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसां नमामि। श्रीरामदूतं शिरसां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसां नमामि। श्रीरामदूतं शिरसां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसां नमामि। श्रीरामदूतं शिरसां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसां नमामि। श्रीरामदूतं शिरसां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसां नमामि। श्रीरामदूतं शिरसां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसां नमामि। श्रीरामदूतं शिरसां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसां नमामि। श्रीरामदूतं शिरसां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसां नमामि। श्रीरामदूतं शिरसां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसां नमामि। श्रीरामदूतं शिरसां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसां नमामि। श्रीरामदूतं शिरसां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं
श्रीरामदूतं शीर्षां नमामि श्रीरामदूतं शीर्षां नमामि मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि श्रीरामदूतं शीर्षां नमामि मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि श्रीरामदूतं शीर्षां नमामि मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि श्रीरामदूतं शीर्षां नमामि मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि श्रीरामदूतं शीर्षां नमामि मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि श्रीरामदूतं शीर्षां नमामि मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि श्रीरामदूतं शीर्षां नमामि मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि श्रीरामदूतं शीर्षां नमामि मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि श्रीरामदूतं शीर्षां नमामि मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि श्रीरामदूतं शीर्षां नमामि मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि श्रीरामदूतं शीर्षां नमामि मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि श्रीरामदूतं शीर्षां नमामि मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि श्रीरामदूतं शीर्षां नमामि मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि श्रीरामदूतं शीर्षां नमामि मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं
श्रीरामदूतं शीर्षां नमामि। श्रीरामदूतं शीर्षां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि। श्रीरामदूतं शीर्षां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि। श्रीरामदूतं शीर्षां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि। श्रीरामदूतं शीर्षां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि। श्रीरामदूतं शीर्षां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि। श्रीरामदूतं शीर्षां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि। श्रीरामदूतं शीर्षां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि। श्रीरामदूतं शीर्षां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि। श्रीरामदूतं शीर्षां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि। श्रीरामदूतं शीर्षां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि। श्रीरामदूतं शीर्षां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि। श्रीरामदूतं शीर्षां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि। श्रीरामदूतं शीर्षां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि। श्रीरामदूतं शीर्षां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं
वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि। श्रीरामदूतं शीर्षां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि। श्रीरामदूतं शीर्षां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि। श्रीरामदूतं शीर्षां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि। श्रीरामदूतं शीर्षां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि। श्रीरामदूतं शीर्षां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि। श्रीरामदूतं शीर्षां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि। श्रीरामदूतं शीर्षां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि। श्रीरामदूतं शीर्षां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि। श्रीरामदूतं शीर्षां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि। श्रीरामदूतं शीर्षां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि। श्रीरामदूतं शीर्षां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि। श्रीरामदूतं शीर्षां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि। श्रीरामदूतं शीर्षां नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वात्मजं वानरयूथमुख्यं श्रीरामदूतं शीर्षां नमामि। श्रीरामदूतं शीर्षां नमामि।